Hari Om Namaste. Let us chant Srimad Bhagavad Gita, 3rd chapter, Karma Yoga, Shlokas 11 and 12. Devan bhavayatanena te deva bhavayantuvaha parasparam bhavayantaha shreyah paramavapsyatha ishtan bhoganhi vo deva दास्यन्ते यज्ञ भाविताः तैर्दत्तान प्रदायैभ्यः यो भुङ्क्ते स्तेन एव सः देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तान प्रदायैभ्यः यो भुङ्क्ते स्तेन एव सः हरिः ओम्।